नष्टां स्मृतिं प्रत्यवरुह्य तुष्यन् तथा ससर्ज इदम् अमोघदृष्टिः यथा अप्ययात् प्राक् व्यवसाय बुद्धिः शब्दस्य हि ब्रह्मण एष पन्थाः यन्नामभिध्यायति धीरपार्थैः परिभ्रमंस्तत्र न विन्दतीर्थान् मया मये वासनया शयानः। एतद् वक्तव्यं भवति शब्दस्य एवं किल। अभूत् मन्ये, परन्तु यदि एकवारं पुनः संक्षेपेण भवान् उद्यात्। शब्दस्य हि ब्रह्मण एष पन्थाः यन्नामभिः ध्यायति धीरपार्थैः परिभ्रमन्। अत्र एतद् तत्र प्रश्नः कृतः। एतदुच्यते इदानीं धारणा आलम्बनत्वं धारणाश्रयत्वं भगवतः विष्णोः कथं भवति इति प्रश्नः कृतः। कुतः इति चेत् अस्माभिः धारणा करणीया इत्युक्तम्। धारणा नाम भगवदवयवानां चिन्तनं स्मरणं स्मृतिः। एवञ्च स्मृतिः नाम कदा स्मृतिः भवति? यदा अस्माकं मनसः भगवान् विषयो भवति तदा स्मृतिः इति वक्तुं शक्यते। परन्तु यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वर्तते। शब्दगोचरत्वम् उच्यते, मनसापि सः गोचरो न भवति इति उक्तम्। एवञ्च मनसः यदि विषयो न भवति, मनसः यदि गोचरत्वं नास्ति, तर्हि कथं वा धारणविषयो भवति? ध्यानविषयः कथं भवति भगवान्? एवं किल प्रश्नः। हे ध्यानं करोतु, भगवतः ध्यानं करोतु इति उच्यते। ध्यानं वा धारणा वा भवेत्। धारणां करोतु, भगवद्विषयिका धारणा भवेत् चेत् अस्माकं मनः तत्र कथं गच्छति? यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति, मनसा सह अप्राप्यः इति उच्यते। एवञ्च मनोविषयत्वं कथं भवति इति प्रश्नः समुत्पन्नः। अतः तस्य उत्तरं दीयते, शब्दस्य हि ब्रह्मण एष पन्थाः यन्नाम विद्यायति धीरपार्थैः परिभ्रमन् तत्र न विन्दतीर्थान् मायामये वासनया शयानः इति उक्तम्। अतः एवञ्च श्रोतव्यादित्वेन विपश्चितानां सम्मतत्वात् स्वतन्त्रत्वात् ब्रह्मादि सर्वजगत्सृष्टृत्वात् सर्वान्तस्थितत्वात् भगवतः सर्वस्य भगवदधीनत्वात्
सर्वगुणपूर्णत्वाच्च शब्दस्य इति वर्तते। शब्दस्य ब्रह्मणः अर्थात शब्दब्रह्मो नाम कः? शब्दब्रह्मो नाम वेदः इत्यर्थः। शब्दब्रह्मः इत्यस्य अर्थः कः? वेदः इत्यर्थः। एवञ्च वेदादि सर्वशब्दराशेः एषः पन्थाः, एषः भगवान् हरिः एव पन्थाः विषयः मुख्यवाच्यः। अर्थात् सकलवेदप्रतिपाद्यत्वं भगवतः वर्तते। सर्वे वेदा यत्पदम् आमनन्ति तपांसि सर्वाणि च यद्वदन्ति इति वर्तते किल। अतः सः कृष्णः एव उक्तवान् वेदैश्च सर्वैरहमेव वेद्यः इति। एवञ्च सर्ववेदविषयत्वम् एवञ्च मुख्यवाच्यत्वं भगवतः वर्तते। अतः यतो वाचो निवर्तन्ते इत्यस्य अर्थः कः? शब्दवाच्यत्वं नास्ति इति नार्थः। यतः वेदैश्च सर्वैरहमेव वेद्यः इति उक्तवान् किल। अतः सकलवेदवाच्यत्वं भगवतः वर्तते एव। एवञ्च यतो वाचो निवर्तन्ते इति शब्दवाच्यत्वं नास्ति इति कथम् उच्यते चेत् साकल्येन शब्दवाच्यत्वं नास्ति इत्यर्थः। अर्थात् पूर्णरूपेण भगवान् शब्दविषयो न भवति। अर्थात् अहं वदामि, भवान् मां प्रति प्रश्नं पृच्छति, तदानीम् अहं वदामि हे भगवद्विषये पूर्णरूपेण अहं संस्कृतभाषाम् आश्रित्य पूर्णरूपेण भगवत्स्वरूपम् अहं वदामि इति वक्तुं न शक्यते, इति वक्तुं न शक्यते। रमापि साक्षात् लक्ष्मीः अपि पूर्ण भगवद् गुणवर्णन परा न भवति। पूर्णरूपेण साकल्येन रूपेण शब्दवाच्यत्वं भगवतः नास्ति। अतः यतो वाचो निवर्तन्ते इति अप्राप्य मनसा सह इत्यस्य अर्थः कः? मनसः अगोचरत्वं भगवतः वर्तते। पूर्णरूपेण भगवतः मनसः गोचरत्वं नास्ति। अर्थात् अस्माकं मनसः अवधिः वर्तते, यत्ता वर्तते तावदेव अस्माभिः ज्ञातुं शक्यते। भगवत् स्वरूपं यद् विद्यते तत् सर्वं ज्ञातुं न वयं समर्थाः। तदेव उक्तम् अर्जुनेन, यदा विश्वरूपं दृष्टवान् नाहं पूर्णरूपेण एतत् सर्वं द्रष्टुमिच्छामि, नाहं द्रष्टुं समर्थोऽस्मि, नाहं ज्ञातुं समर्थोऽस्मि। अनन्तबाहूदरवक्त्रेत्रं पश्यामि त्वं सर्वतोऽनन्तरूप। अतः प्रत्येकरूपेण तत्तदवयवानां तत्तद्गुणानां पूर्णरूपेण अस्माकं ज्ञानं न भवति भगवतः। अतः मनसा सह अप्राप्य मनसा सह इति उक्तम्। मनसः अगोचरत्वं वर्तते। कथं? पूर्णरूपेण भगवत्स्वरूपस्य मनसः अगोचरत्वम् इत्यर्थः। कदाचित् अस्माभिः गृहे एवम् उच्यते, यदि बालकः मातरं प्रति आगत्य दूरदर्शनमध्ये यत्किञ्चित् सः पश्यति, अयं तु अत्यन्तं बालकः वर्तते, तृतीयवर्षीयः भवेत् अथवा चतुर्थवर्षीयः भवेत् बालकः। बालकः मातरं पृच्छति, हे एतत् किम्, एतत् किम्? ऐ लव् यू इति सः वदति। अस्य अर्थः कः इति पृच्छति। माता किं वदति? एतत् सर्वं तव इदानीं न ज्ञायते।
अतः प्रश्नं मा करोतु। एवं चालकस्य मनसः बहवः विषयाः पूर्णरूपेण ज्ञातुं तदानीं न शक्यते। तद्वदेव अस्माकमपि इदानीमपि अस्माकं जगति बहवः विषयाः सन्ति। तेषु विषयेषु अस्माकं ज्ञानं न भवति, ज्ञातुमपि न शक्यते। मनसः अगोचरत्वं भवति। आकाशस्य वैशाल्यं कथम् अस्ति इति किं ज्ञातुम् अस्माकं शक्यं वा? नैव शक्यम्। अतः सर्वमपि वस्तु मनसः पूर्णरूपेण मनसा ज्ञातुं न शक्यते। एवञ्चेत् भगवत्स्वरूपं कथं वा मनसा ज्ञातुं शक्यते पूर्णरूपेण? अतः श्रुतिषु उक्तं यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। केनापि प्रकारेण किञ्चित् विषयत्वं नास्ति इति नार्थः। भगवान् सर्वोत्तमः वर्तते, सः लक्ष्मीपतिः वर्तते। गजेन्द्रं स एव रक्षितवान्, पूतनां स एव निहितवान् इत्यादि बहवः विषयाः अस्माकं तद्विषये ज्ञाताः। एवञ्च तादृशरूपेण ज्ञानविषयत्वं वर्तते एव, परन्तु भगवत्स्वरूपं पूर्णरूपं यद्वर्तते, भगवद्गुणाः ये सन्ति, अनन्तानन्तगुणाः ये सन्ति, तेषां पूर्णरूपेण अस्माकं ज्ञानं न भवति इत्येव उच्यते। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति उच्यते। अतः अत्र उच्यते शब्दस्य हि ब्रह्मणः एषः पन्थः, अर्थात् वेदादि सर्वशब्दराशेः एषः पन्थः, एषः हरिः पन्थाः, अर्थात् अयमेव विषयो भवति। यन्नामभिः ध्यायते धीरपार्थैः तदेव उक्तम्। इन्द्रादिनाम्नां पुरन्दरादिष्वेव रूढत्वात् हरेः तन्नामवाच्यत्वे रूढेः क्वापि अप्रयोजकत्वं स्यात् इति चेत् यन्नामभिः तदेव उच्यते। यन्नामभिः मायामये ईश्वर इच्छा निर्मितत्वात् मायामये अस्मिन् संसारे माया अत्र वर्तते, मायामये इति वर्तते। मायामये परिभ्रमन् तत्र न विन्दते अर्थान् वासनया शयानः इति वर्तते। मायामये, मायामये इत्यस्य अर्थः कः? मायामये इत्यस्य भ्रान्तिकल्पितम् इति नार्थः, किन्तु माया नाम भगवदीया शक्तिः, भगवदिच्छा शक्तिः माया इत्युच्यते। अतः मायामये इत्यस्य भगवदिच्छया निर्मिते अस्मिन् प्रपञ्चे मायामये इत्यस्य अयमेव अर्थः। तदधीने ईश्वर इच्छा निर्मिते इत्यर्थः। मायामये इत्यस्य ईश्वर इच्छा निर्मिते तदधीने अस्मिन् संसारे शयानः, किमपि अजानन् वर्तमान। अतः शयानः इति उच्यते। निद्रां करोति अर्थात् निद्रायाम् अस्माकं किमपि ज्ञानं न भवति। अतः शयानः इत्यस्य किमपि अजानन् वर्तमानः। अतएव वासनया, नानाकर्मवासनया नानायोनिषु परिभ्रमन् बहुभिः जन्मभिः अस्माभिः बहूनि कर्माणि आचरितानि सन्ति। अतः नानाकर्म संस्काराः अस्मासु अस्माकं मनसि वर्तन्ते एव। अतएव पूर्वतनम् एकैकं कर्म स्वीकृत्य इदानीं जन्म अस्माभिः स्वीक्रियते। एवं रूपेण नानायोनिषु
परिभ्रमन् परिभ्रमन् अटन् यः जीवः परिभ्रमन् तत्र न विन्दते अर्थान् मायामये वासनयाशयानः तस्य दीः यत्पुरन्दरादिकम् इन्द्रादिनामभिः ध्यायति तत्र पुरन्दरादौ अर्थान् इन्द्रादिनाम्नाम् अनुपहत परमैश्वर्यादिलक्षणान् न विन्दते अलम बुद्धिं न प्राप्नोति अनुपहत परमैश्वर्यादि लक्षणं कुत्र वर्तते भगवती हरौ एव वर्तते इन्द्रः इत्यस्य अर्थः कः यदि परमैश्वर्ये इति धातुः तेन धातुना समुत्पन्नः इन्द्रः इति रूपं परन्तु अनुपहत परमैश्वर्यादि लक्षणं कुत्र वर्तते भगवती एव वर्तते अतः तान् लक्षणान् परिभ्रमन् पुरन्दरादिषु पुरन्दरः इत्यादि शब्देषु अर्थान् इन्द्रादिनाम्नां परमैश्वर्यादि लक्षणान् न विन्दते अलम बुद्धिं न प्राप्नोति किंच तदुपास्य तेभ्यः पुरुषार्थांश्च न लभते अतः तेभ्यः पुरुषार्थांश्च न लभते सः तदेव उक्तम् एवञ्च एवञ्च तत्र ऐश्वर्याद्यर्थानाम् असम्भवात् शब्दस्य ब्रह्मणे तपन्ताः यन्नामभिः ध्यायति धीरपार्थैः परिभ्रमन् तत्र न विन्दते अर्थान् मायामये वासनयाशयानः इति उक्तम् एवञ्च पूर्णरूपेण अस्य अर्थः कः मनोनिग्रहार्थम् अन्यदपि साधनं वर्तते मनोनिग्रहः कदा भवति अस्माकं धारणा कथं भवति इति चेत् यदा सर्वे शब्दाः सर्वाणि नामानि सर्वे शब्दाः भगवद्वाचकाः सर्वाणि नामानि भगवन्तमेव प्रवदन्ति इति सर्वशब्देष्वपि भगवन्नामत्वम् अस्माभिः ज्ञातव्यं भवति सा प्रज्ञा अस्माकं मनसि सर्वदा जागृता भवेत् एवञ्च इन्द्रादिनाम्नां मुख्यार्थः कः भगवान् हरिरेव इति अस्माकं ज्ञानं भवेत् परन्तु संसारबद्धः अयं जीवः एतत् सर्वम् अविज्ञाय इन्द्रः पुरन्दरः इत्यादि नाम्नाम् अयमेव सुरराजः अयमेव इन्द्रः इति तत्रैव इन्द्रशब्दं सः प्रयुङ्क्ते एवञ्च तान् इन्द्रादीन् उपास्य सः मोक्षादिपुरुषार्थं नैव लभते नैव प्राप्नोति अतः सकलशब्दवाच्यत्वं भगवती एव वर्तते इति ज्ञात्वा इन्द्रादीनाम् उपासनम् अग्नेः उपासनम् इत्यस्य लौकिकाग्नेः उपासनम् इति नार्थः अंगानि नयति इति अग्निः अग्रे नयति इति अग्निः इति अग्निशब्दस्य बहवः अर्थाः सन्ति अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विदम् इति श्रुतौ अपि अग्निम् ईळे अहं पुरोहितम् अग्निम् ईळे अहं पुरोहितम् अनादिकालतः सज्जनानां हितकरम् अग्निम् अग्निनामानं भगवन्तं हरिम् अहं ईडे अहं स्तोत्रं करोमि
इत्यर्थः। तत्र अग्निशब्दस्य बहवः अर्थाः निरूपिताः। अतः अग्निशब्दस्य मुख्यार्थः कः? भगवान् हरिः इति ज्ञानं भवेत्। यदि लौकिकाग्निः अग्निशब्दार्थः इति यदि जानाति, इन्द्रशब्दस्य अयमेव देवराजः वर्तते, अयमेव इन्द्रः इति यदि ज्ञानं भवति, तर्हि अस्माकं मोक्षः न उपलभ्यते। एवञ्च सकलशब्दानां मुख्यार्थत्वं भगवति वर्तते इत्यपि ज्ञानम् अस्माकम् आवश्यकम्। एवञ्च मनोनिग्रहः धारणा कदा भवति इति चेत् यदा सकलशब्दवाच्यत्वं भगवतः वर्तते इति यदा ज्ञानं भवति, तदानीमेव अस्माकं धारणा अपि कर्तुं शक्यते, ध्यानमपि कर्तुं शक्यते इति वक्तुम् इदानीम् एतत् सर्वं प्रवृत्तम्। हम्म? हम्म। आचार्य इत्युक्ते यत् वेदेषु तत्र इन्द्र वरुण आदीनि नामानि ये अस्माभिः दृश्यन्ते दरीदृश्यन्ते ते नामानि तेषु रूढिः वर्तते, विद्वद्रूढिः इति वर्तते। विद्वद्रूढिः भगवति वर्तते, लौकिकरूढिः इन्द्रादिषु वर्तते। इन्द्रादिषु इन्द्रादिषु वर्तते। अत एव किमुच्यते? इन्द्रं वरुणं वायुं यं वदन्ति इत्यादि श्रुतिषु तदेव उच्यते। अतः नामानि सर्वाणि यमाविशन्ति तं वै विष्णुं परममुदाहरन्ति इति वर्तते। नामानि सर्वाणि यमाविशन्ति तदेव उक्तं। यो देवानां नामधा एक एव, यो देवानां नामधा, देवानां नामधा, नामधारकः एक एव, श्रीकृष्णः एव। परममुख्यवृत्त्या मुख्यवृत्तिः परममुख्यवृत्तिः इति वर्तते। अतः परममुख्यवृत्त्या इन्द्रशब्दस्य अनितरसाधारणपरमैश्वर्यमत्वं हरौ वर्तते। अतः इन्द्रो नाम इन्द्रः इत्यस्य इन्द्रशब्द परममुख्यवृत्त्या इन्द्रशब्दवाच्यत्वं भगवति वर्तते इति ज्ञातव्यम्। आचार्य यः ऋक् भवता इदानीं प्रस्तुता यो देवानां नामधा एक एव तं सम्प्रश्नं भुवनायञ्च सर्वा। यो देवानां नामधा एक एव तं प्रश्नं भुवनायन्त्यन्या स्वस्ति विश्वतश्चक्षुरथ विश्वतो मुखो विश्वतो बाहुरथ विश्वतस्पात् तं बाहुभ्यां दमाति दम्पतत्रैद्याभा भूमि जनयन् देव एकाः। एतदेव किल विश्वतश्चक्षुरथ विश्वतो मुखो विश्वतो बाहो विश्वतस्पात् कः? भगवान् हरिः एव। स एव यो देवानां नामधा, सर्वदेवानां नामधा, नामधारकः एक एव। कः? यः विश्वतश्चक्षुः विश्वतो मुखः वर्तते, हरिः स एव। एवञ्च परममुख्यवृत्त्या सकलशब्दवाच्यत्वं भगवती हरौ एव वर्तते, विष्णौ एव वर्तते इति उच्यते। शब्दस्य हि ब्रह्मण एष पन्थाः यन्नाभविर्ध्यायति धीरपार्थैः परिभ्रमन्तत्तन विन्दतेऽर्थान् मायामये वासनयाशयानः। यः मायामये अस्मिन् संसारे वासनयाशयानः, यः शयानः वर्तते, अजानन् वर्तते संसारे, अर्थात् अज्ञानी एव वर्तते, सः वासनया अस्मिन् संसारे नानायोनिषु परिभ्रमन् जीवः
तस्य दीहि यत् पुरन्दरादिकं तदेव उच्यते न विन्दते सः इन्द्रशब्दस्य मुख्यवृत्त्या सः भगवान् हरिः इति अर्थं सः न विन्दते अतः कविः नामसु यावदर्थः स्यात् अप्रमत्तो व्यवसाय बुद्धिः सिद्धे अन्यथार्थे नयतेत तत्तत्परिश्रमं तत्र समीक्ष्यमाणः इति उत्तरत्र अतएव उच्यते। एवञ्च हरिरेव परमैश्वर्य अधिगुणाकरत्वेन मुख्यतः अभिधेयः स एव एवञ्च अतः एतत् कुतः उक्तम् एतत् कुतः उक्तं नाम अस्माभिः पूर्वं किमुक्तं धारणा करणीया इति उक्तं धारणा नाम मनसः विषयत्वं भगवद्विषयक मनस्थितिः अस्माकं मनः भगवदवयदानां चिन्तनं अस्माकं मनः भगवदवयानां चिन्तनं करणीयं किल परन्तु परमेश्वर्य बहवः देवाः सन्ति किल किम् इन्द्रादीनां बहूनां देवानां स्मरणं न भवेद्वा इति चेत् न भवेत् धारणा विषयत्वं तेषु न भवेत् यदि तत्र मनः क्रियते अर्थात इंद्रादीनाम् उपासना यदि क्रियते तर्हि फलं किंचित् उपलभ्यते एव परन्तु मोक्षः न भवति अहं भोगप्रदोवस्थ मोक्षदस्तु जनार्दनः इति वर्तते मोक्षः पुनः जनार्दनादेव भवति तज्ज्ञानमेव आवश्यकम् अतः मुख्य अभिधेयः यः वर्तते हरिः स एव धारणा विषयो भवेत् अर्थात् स एव स्मर्तव्यः इति अन्यत् सर्वम् अस्मर्तव्यम् अतएव आचार्यैः मध्वाचार्यैः वारं वारम् उच्यते स्मर्तव्यः सततं विष्णुः विस्मर्तव्यो न जातुचित् सर्वे विधिनिषेधाः स्युः एतयोरेव किंकराः स्मर्तव्यः सततं विष्णुः सर्वदा श्रीकृष्णस्य स्मरणं करणीयम् विस्मर्तव्यो न जातुचित् कदापि भगवतः विस्मरणं न भवेत् कुतः सर्वे विधिनिषेधाः स्युः एतयोरेव किंकराः एतयोः एव किंकराः वर्तन्ते सर्वे विधिनिषेधाः सकलशास्त्राणाम् अध्ययनं भागवतादीनाम् अध्ययनं महाभारतस्य अध्ययनं पुराणानादीनां पौनःपुन्येन अध्ययनम् इत्यादीनां कुतः तत्र प्रयत्नः कुतः अस्माकं कुतो वा अस्माकं प्रवृत्तिः तत्र इति चेत् अन्तिमविषयः कः किमेतद् अध्ययनेन अस्माकम् उपलभ्यते अन्तिमफलत्वेन इति चेत् स्मर्तव्यः सततं विष्णुः निरन्तर हरिस्मरणं भवेत् तदर्थं समग्रशास्त्रस्य अध्ययनं भवति यदि भगवतः स्मरणं यदि न जायते अन्यदेव वारं वारं यदि स्मर्यते तर्हि तत्सर्वं व्यर्थम् तदेव उक्तं किल भागवते आरंभे एव तदेव उक्तं किमुक्तं भागवते एव प्रथमस्कन्धे एव विश्वक्सेन कथायां रतिं नोत्पादयेत् यदि श्रम एव हि केवलम् इति विश्वक्सेन कथायां रतिं नोत्पादयेत् यदि श्रम एव हि केवलम् अस्माकं सर्वोऽपि
यत्नः व्यर्थः। यदि अस्माकं विश्वक्सेनकथायां भगवत्कथायां श्रीकृष्णकथायां यदि रतिर्न भवति, आसक्तिः यदि न जायते, आदरः यदि न दृश्यते, अर्थात् तत्र भक्तिर्न भवति, अर्थात् अस्माकं मनः श्रीकृष्णे यदि प्रवृत्तिं न करोति, तर्हि सर्वोऽपि अस्माकं यत्नः विफलः व्यर्थः इति उक्तम्। अतः सर्वस्यापि शास्त्रस्य कुत्र तात्पर्यं तदेव उक्तं। सर्वे विधिनिषेधास्यो एतयोरेव किङ्कराः। एतयोः कयोः? एतयोः इत्यस्य अर्थः कः? स्मर्तव्यः सततं विष्णुः। सर्वदा भगवतः स्मरणं भवेत्, विस्मर्तव्यो न जातुचित्। कदापि भगवतः विस्मरणं न भवेत्, सर्वदा स्मरणमेव भवेत् इति प्रधानार्थः। सर्वस्यापि शास्त्रस्य अयमेव सारः विचारः। अत एव उच्यते मुख्य अभिधेयः इति स एव स्मर्तव्यः इति। अन्यत् सर्वं न स्मर्तव्यं प्राधान्येन। अतः इति अत्र धारणा विषयत्वं भगवती एव भवेत् इति अत्र उच्यते। अनुपसर्गेऽपि धीरपार्थैः इति वर्तते वा न वा भवतां पुस्तके? पूर्वश्लोके शब्दस्य हि ब्रह्मणयेत पन्थाः यन्नामभिः ध्यायति धीरपार्थैः। आमामां धीरपार्थ अर्थः यन्नामभिः ध्यायति धीः अपार्थैः। एवमेव। धीरपार्थैः इति न, धीः अपार्थैः इति पदच्छेदः। विसर्गलोप नैव, धीः अपार्थैः नैव वा? नैव, धीः अपार्थैः। धीः इत्यस्य विसर्गः वर्तते, विसर्गस्य विसर्जनीयस्य सः इति सकारः, सकारस्य सजुषोरुः इति ऋत्वम्, एवञ्च धीरपार्थैः इति भवति। एवं लिखितम्, एवं लिखितम्। एवमेव लिख्यते। आम्। ध्यायति धीः, धीः ज्ञानाश्रयः पुरुषो वा, अपार्थैः इत्यनेन संयोज्य यद् अपार्थैः यस्मिन् पुरन्दरादौ अपार्थैः इन्द्रादिनामभिः पुरन्दरादिकं ध्यायति तत्र पुरन्दरादौ इति वा। सर्वनामायतो विष्णुः तदन्यार्थान्न तु स्मरेत् इति स्मृतिः प्रसिद्धा वर्तते। सर्वनामायतो विष्णुः, सर्वाण्यपि नामानि यमाविशन्ति तं वै विष्णुं परममुदाहरन्ति इति वर्तते। अतः सकलशब्दवाच्यत्वं भगवती एव वर्तते। वेदैश्च सर्वैरहमेव वेद्यः इति उक्तवान् किल। अतः वेदगत सकलशब्दवाच्यत्वं कुत्र वर्तते? भगवति कृष्णे एव वर्तते। हरये नमः। श्रीकृष्ण। आचार्य एकः लघुप्रश्नः कर्तुं शक्नोमि वा? एकनिमेषं। भवतां सिद्धान्तविषये प्रश्नः वस्तुतः। मया कदाचित् किञ्चित् पूर्वं माध्वसिद्धान्ते किञ्चित् काचित् जिज्ञासा आसीत्। तत्र वस्तुतः
स्वयं मध्वाचार्यः उक्तवान् वा यत् जीवानां त्रैविध्यं वर्तते? अस्मिन् त्रैविध्ये केचन नित्यबन्धाः, नित्यमुक्ताः एवं केचन नित्यनरकगामिनः वर्तते इति सत्यं वा? ते अयम् नरकगामिनः के भवितुं शक्नुयुः? के इति अस्माकं ज्ञानं नास्ति। कथं ज्ञायते? त्रिविक्रमः इदानीं तत्र मध्वाचार्यैः किमुक्तं? जीवत्रैविध्यम् इत्युच्यते। जीवत्रैविध्यं नाम केचन मुक्तिगामिनः, केचन नित्यसंसारिणः, केचन अन्धन्तमोगामिनः इति वर्तन्ते। परन्तु वयम् इदानीं कस्मिन् वर्गे अस्माकं प्रवेशः? किम् अहं मोक्षं प्रति गन्तुम् अहम् अर्हो वा न वा? यः कोऽपि न जानाति। एतत् सर्वं ज्ञातुं शक्यते। यः कृष्णभक्तिं करोति सः अवश्यं मनुष्योत्तमः एव। मनुष्योत्तमः, मनुष्यमध्यमः, मनुष्य अधमः इति विभागः। मनुष्योत्तमः, मनुष्योत्तमानाम् एव मोक्षः। मनुष्यमध्यमानां नित्यसंसारः। मनुष्य अधमानां नरकगामित्वम्। अर्थात् अंधन्तमादिकम्, अंधन्तमः प्रविशन्ति। अंधन्तमः प्रविशन्ति ये अविद्यायाम् ऊरताः, ईशावास्योपनिषदि उक्तं किल। एतत् सर्वं मध्वाचार्यैः उक्तम् इति सर्वे जानन्ति। परन्तु मध्वाचार्यैः इदं प्रथमतया एतत् सर्वं न उक्तम्। श्रीकृष्णेन भगवद्गीतायां यदुक्तं तदेव अनूदितं। तदेव सर्वैरपि आचार्यैः एतदेव उच्यते। आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि अप्राप्य मां निवर्तन्ते मृत्युसंसारसागरात् इति वर्तते किल। अतः तत्र सात्विकाः वर्तन्ते, राजसाः वर्तन्ते, तामसाः वर्तन्ते इति उक्तं श्रीकृष्णेन। ये सात्विकाः सन्ति तेषामेव मोक्षः, ये राजसाः सन्ति तेषाम् एव नित्यसंसारः, ये तामसाः सन्ति तेषां नित्यनरकम् इति स्वयं श्रीकृष्णः एव भगवद्गीतायाम् उक्तवान्। अतः नायं मध्वाचार्यः इदं प्रथमतया उक्तवान्। परन्तु सर्वे एवं वदन्ति, अज्ञानिनः एवं वदन्ति। परन्तु न केवलं मध्वाचार्यैः एतदुच्यते, शङ्कराचार्यैः, रामानुजाचार्यैः, वल्लभाचार्यैः सर्वैरपि एतदेव उक्तम्। परन्तु अतः मध्वाचार्यैः जीवत्रैविध्यम् उक्तं। मनुष्योत्तमाः, मनुष्यमध्यमाः, मनुष्य अधमाः इति मनुष्येषु अयं विभागः कृतः। अतः अस्माभिः मध्वाचार्यस्य मतं न स्वीक्रियते इति सर्वे जनाः वदन्ति। सामान्यजनाः एवं वदन्ति, सामाजिकाः एवं वदन्ति। तेषां ज्ञानं नास्ति। अयं विभागः न मध्वाचार्यैः कृतः, किन्तु भगवद्गीतायाम् एव श्रीकृष्णेन एतत् सर्वम् उक्तम्। अतः तदेव सर्वैरपि आचार्यैः एतदुक्तमेव, न केवलं मध्वाचार्यैः। परन्तु मध्वाचार्याणाम् उपरि दोषारोपः करणीयः इति कुदृष्ट्या मध्वाचार्यैरेव एवम् उक्तम्, अन्यैः नोक्तम्
इति उच्यते तावदेव तथा नास्ति मम तु जातं वा प्रश्नः वर्तते यत् एतेषां जीवानां राजसा सत्त्व तमसिकत्वा परिवर्तितुं शक्यते न वा? नैव वयं वयं राजसाः तामसाः अथवा सात्विकाः इति कः जानाति देवाः जानन्ति अस्माकं विषये अस्माकं ज्ञानं न न वर्तते किम् अहं वक्तुं किमर्थं समर्थो वा निर्दिश्यते? किम् अहं वक्तुं समर्थो वा हे पद्मावती भवती मनुष्योत्तमा कथं मम ज्ञानं वर्तते अयं मनुष्यमध्यमः अयं मनुष्योत्तमः अयं मनुष्य अधमः इति यद्यपि वक्तुं न शक्यते परन्तु किमेतत् अस्मिन् जीवने न दृश्यते आचार्य? हा? परन्तु किमेतत् सर्वम् अस्मिन् जीवने न दृश्यते वा? एवं परन्तु तेषां स्वभावं परिदृश्य अर्थात् दृष्ट्वा अस्माभिः अयं मनुष्योत्तमः इति वक्तुं शक्यते यतः कदापि हरिनामं हरेः नाम यद्वर्तते तन्न वदति यः अस्माकं मते सः मनुष्याधमः शास्त्रेषु आसक्तिर्नास्ति नास्तिको भवति तादृशपुरुषः मनुष्य अधमः इति अस्माभिः उच्यते परन्तु शास्त्रेषु उदाहरणानि वर्तते यत् अजमील आदयः पापिनः सन् अनन्तरं महाभागवतः अभवन् इति भागवताः अभवन् इति वर्तते परन्तु तत्र किमुच्यते अयन्तु ऋष्यादिविषयो वा इति वर्तते ऋषिर्देवादिविषयः अयं नियमः सः देवः भवति ऋषिर्भवति कश्चित् उत्तमज्ञानी भवति तादृशाः जनाः तथा कुर्वन्ति अत एव नवम अध्याये भगवद्गीतायां नवम अध्याये श्रीकृष्णः एव वदति अयं श्लोकः कः नवमाध्याये वर्तते भजते माम् अनन्यवाक् साधुरेव सद्मन्तव्यः सम्यक् व्यवसितो हि सः इति वर्तते परन्तु अयम् अस्माकं विषयेन इदानीम् अहम् उन्मत्तः अस्मि इदानीं मद्यपानादिकं सर्वं कुर्वन् अस्मि आगामिनि जन्मनि अहम् अत्यन्तं सज्जनो भवामि इति सर्वैः वक्तुं न शक्यते परन्तु केचन तु भवितुं शक्नुवन्ति एवम् अजामिलः तथा कृतवान् परन्तु सः देवः ऋषिः भवेत् मुनिः भवेत् उत्तमः भवेत् तद्विषये एव अयं श्लोकः प्रस्तुतः वर्तते सर्वान् प्रति अयं श्लोकः न परन्तु ये हरिभक्तिं कुर्वन्ति ते कथमपि स्व अधमत्वं परिवर्तयितुं न शक्नुवन्ति वा? शक्नुवन्ति अतः कीदृशः कः कीदृशः वर्तते इति अस्माकं ज्ञानं न भवति इदानीम् अतः सर्वैरपि भगवद्ध्यानादिकं भगवन्नामस्मरणादिकं सर्वैरपि कर्तव्यं भवति अयं जीवः कीदृशः अयम् उत्तमो वा मध्यमो वा अधमो वा अस्माकं ज्ञानं नास्ति अहं कीदृशः इदानीं ममैव ज्ञानं नास्ति सर्वदा अस्मिन् मार्गे अहम् इदानीं
चलामि तावदेव। यदि भगवति भक्तिर्वर्तते, आदरः वर्तते, भक्तिं करोति, नामग्रहणं करोति, नामकीर्तनं यदि यः करोति सः उत्तमः एव, सः मनुष्योत्तमः भवितुम् अर्हति इति अस्माभिः अनुमानं क्रियते। अयं मनुष्योत्तमः सर्वदा भगवद्भक्तिकरणात् इति अनुमानं कर्तुं शक्यते। तद्भवति। यदि यदि अस्माकं मनसि भक्त्यादि भावना यदि न भवति तर्हि यदि भक्तिर्वर्तते तर्हि सः उत्तमः भवत्येव, तत्र चिन्ता नास्ति। अस्मत् सम्प्रदाये तत् कथं निरूप्यते यत् यः केचनः पूर्वम् अधमः आसीत्, सः यदि सुकृतिं लभ्यते, भक्तिसुकृतिं लभ्यते इत्युक्ते किमपि सत्कार्यं कृत्वा सः तदनन्तरं भगवत् इत्युक्ते केनापि साधुना सह मेलितुं शक्नुयात् इति। परन्तु सुकृतिम् आलब्ध्वा सः कथमपि तत् प्रवृत्तिं कर्तुं न तदेव श्रीकृष्णः एव एवम् उक्तवान्। किमिति? अपि चेत् सुदुराचारः भजते माम् अनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः इति वर्तते। अपि चेत् सुदुराचारः, दुराचारं बहु कृतवान् इदानीं, परन्तु अनन्यभक्तो भूत्वा यदि भगवद्भजनं क्रियते तर्हि सः साधुः एव इति उक्तं। तद् आवश्यकं, तत् समीचीनमेव। येऽपि स्युः पापयोनयः इति श्लोकः अपि। एवं येऽपि स्युः पापयोनयः भवति, ते भक्ताः एव। प्राक्तं कर्मवशतः ते इदानीं किञ्चित् अधर्मम् आचरन्ति, तावदेव। इत्युक्ते ते नित्यं नरकं गन्तुं न अर्हन्ति। एवम्। यतः तेषाम् आचारे विचारे च व्यत्यासः समुत्पन्नः किल इदानीं। ते इदानीं भगवद्भक्ताः सञ्जाताः, अतः तेषां मुक्तिः भवत्येव। अतः तेषां कृते नित्यनरकादिकं न भवति। परन्तु के नित्यनरकगामिनः? इदानीं विदेशे विद्यमानाः सन्ति, मद्यपानादिकं, गोमांसस्य भक्षणम् इत्यादिकं कुर्वन्ति। तेषाम् अयं स्वभावः, तद्देशे अयम् आचारः वर्तते, तथैव सर्वे कुर्वन्ति। परन्तु एतत् न करणीयम् इति ज्ञात्वा यदि सः तत्सर्वं परित्यज्य, यथा भवन्तः इदानीं श्रीकृष्ण अनुवर्तिनः समुत्पन्नाः, तथैव यदि यः कोऽपि श्रीकृष्णम् अनुवर्तमानः सन् यदि भक्तिं करोति, भक्तिं विधास्यति, सः भक्तो भवति। अपि चेत् सुदुराचारः भजते माम् अनन्यभाक् सः साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः इति उच्यते। अतः तद्भवति। परन्तु इतोपि केचन वर्तन्ते ये नित्यं नरकं गमिष्यन्ति इति भवतां गमिष्यन्ति एव। यतः बहु उपदेशेनापि तेषां मनः कदापि परिवर्तनं नैव गच्छति।
आजीवं भगवद्वेषमेव कुर्वन्ति। आ, इदानीं कश्चन चोरः भवति। चोरः या शिक्षा वर्तते शिक्षाम् अनुभूय समाजं प्रति आगच्छति। अनन्तरं पुनः यदि चौर्ये पुनः प्रवृत्तिं यदि करोति तदानीम् अस्माभिः उच्यते अस्य स्वभावः एव एवं वर्तते, कदापि अयं परिवर्तनं न प्राप्नोति इति। तादृशपुरुषः सः हन्तन्तमः गच्छति, नित्यनरकं गच्छत्येव। आजीवं सः स्वभावव्यत्यासः तस्य यदि न भवति तर्हि तस्य पुनः मुक्तिः इति न उच्यते। एवञ्च यः भगवत्सेवां करोति तस्य मुक्तिः, यः भगवतः विद्वेषं करोति किं तस्यापि मुक्तिः वा? एवञ्च सर्वैरपि द्वेष एव कुर्यात्, उत वा भगवद्भक्तिः अनुसरणं भवति? एवं किल? अतः तथा नास्ति। यः आजीवनम् अन्तिमक्षणपर्यन्तमपि अन्तिमक्षणपर्यन्तं यस्य स्वभावस्य परिवर्तनं न भवति स पुनः नित्यनरकं गच्छति इति उच्यते। यः परिवर्तनं प्राप्य पुनः भगवद्भक्तिम् अन्तेपि यदि करोति तर्हि सः नित्यनरकं नैव प्राप्नोति। अस्तु, अहं किमर्थम् एतत् पृष्टवान्, केचन रूस् देशे वर्तते केचन जनाः ये स्वम् आख्यायति वयं माध्वानुयायिनः, परन्तु ते, भवान् श्रुतवान् तेषां विषये वा? नैव। रूस् देशे ये केचन ये स्वयं मन्यते माध्व अनुयायिनः, किन्तु ते अन्यान् वैष्णवान् अपकरोति, निन्दं कुर्वन्ति, कठोरं निन्दं कुर्वन्ति। विशेषतः गौडीय वैष्णवान् प्रति ते निन्दं नितरां कुर्वन्ति, परन्तु स्वं माध्वानुयायिनं मन्यन्ते। कुत्र? रूस् देशे कुत्रचित् वर्तन्ते, मोस्कौ अन्यनगरे ते वसन्ति। ते पूर्वं ते मम गुरोः यः गुरुः इत्युक्ते मम परमगुरोः ते शिष्याः पूर्वम् आसन्। किं वा, ते न केवलं शिष्याः परन्तु सन्यासिनः आसन्, बहुज्ञानिनः, संस्कृतज्ञानिनः, अत्यन्तः विद्वांसः। परन्तु किञ्चित् कालानन्तरं ते स्वगुरुं प्रति द्वेषं कर्तुम् अकुर्वन्। तदनन्तरं शनैः ते अपतन्, पतितवन्तः, इत्युक्ते सन्यासं विहाय तत्र किं नाम संसारजीवनम् अकुर्वन्, इत्युक्ते विवाहं कृतवन्तः इत्यादि। परन्तु इतोपि ते, भवान् जानाति गोविन्दाचार्य विशिष्टः विद्वान्, प्रख्यातः माध्व सम्प्रदाय गोविन्दाचार्य, जानाति भवान्? अहं जानामि। ते तं प्रति आश्रयं कृतवन्तः, यत् अस्मान् कृपया पाठयतु, माध्वसिद्धान्तं पाठयतु। एवमेवं तत् इदानीं चलति बहुवर्षं, प्रायः 10 वर्षम् अथवा किञ्चित् अधिकं सः तान् पाठयति, परन्तु ते तत् शुद्धज्ञानम् अपकराय प्रयुज्यन्ति, प्रयोगं कुर्वन्ति इति महान् इदानीं किं नाम प्राब्लम्स् वर्तते, यतोहि बहवः वैष्णवाः तान् विश्रुत्य
Прабхупадам त्यक्तवन्तः, Гаудия Махапрабхум त्यक्तवन्तः इत्यादि महान् कोलाहलं ते कुर्वन्ति। अत एव कथञ्चित् तेषां प्रतिकारः करणीयः। ते किं च ते एकं ग्रन्थं लिखितवन्तः, कुत्र गौडीय सम्प्रदायस्य यत् श्राद्धा वर्तते तत्र महाप्रभु षड्गोस्वामी इत्यादि सिद्धान्तं ते सर्वम् अपकारं कृतवन्तः, निन्दं कृतवन्तः। एतत् बहु कष्टम्। अत एव अहं पृष्टवान् भवतां, यतोहि ते एवं वदन्ति यत् स्व इत्युक्ते मध्वसिद्धान्तं स्वमतं कथञ्चित् स्वीकृत्य ते अन्यान् प्रति उपदेशं कुर्वन्ति यत् वयं मध्वानुयायिनः, वयं तत्त्ववादं जानीमः, एवं यत् गौडीय सम्प्रदायः तत् असत्यं, तत् पूर्वं सर्वं परिवर्तितम् एव इति तेषां प्रचारः तादृशः वर्तते। आम्, अत एव यदि कथञ्चित् भवन्तः अपि तेषां प्रति प्रतिकारं कुर्वन्ति चेत् समीचीनं भवति, यतोहि बहवः वैष्णवाः श्रद्धां तत्र तेषां यन्मतं वर्तते इदानीं भवान् यद् वदति, इस्कान् जनाः किं कुर्वन्ति? इस्कान् अनुयायिनः तथैव कुर्वन्ति किल? न ते पूर्वं गौडीय वैष्णवाः आसन्, परन्तु इदानीं न गौडीय वैष्णवाः। न गौडीय वैष्णवाः, न ते मध्व सिद्धान्तगामिनः। माध्वगौडीय अनुयायिनः। न गौडीय न, मध्व इत्युक्ते तत्त्ववादिनः मन्यन्ते स्वयम्। एवम्, इस्कान् मध्ये तथैव वर्तते इदानीं। न इस्कोन् वर्तते इस्कोनतः अपि तत्र गच्छन्ति केचन जनाः। I try to say that they before they were Gaudiya Vaishnava, but now they leave Gaudiya Vaishnava Siddhantam. Madhva Sampradaya, they call himself Madhva Sampradaya followers, and they preach very bad things towards Prabhupada, towards ISKCON, towards all Gaudiya missions. Not only ISKCON, everyone. Yeah, they preach very bad things. They have few scholars. They know Sanskrit very well, and they find some shlokas, and put and explain that this is useless. What Gaudiya Vaishnava, what Prabhupada says, what Mahaprabhu, it's everything total useless. Yeah, it's a very serious problem, and it will be very nice if you somehow maybe, I don't know, but maybe somehow you write some articles or whatever about this, that we are also part of Gaudiya Vaishnava, also part of Madhva Sampradaya, we all Vaishnava. Maybe we have some we have some differences between our Siddhanta. Small difference exists, but still we all Vaishnava. Yes, Acharya? Yes. We all Vaishnava, we all following Krishna, yes, Bhagavad Gita. There are only few differences are there. Only few. Yes. But they make its big difference. It's totally wrong. They say that it's Gaudiya Vaishnava is totally wrong. Okay. Yeah. Because in Mayapur also, there they situated the statue of Madhvacharya also. There.
in Mayapur, Mm. in Chaitanya Mandir. Mm. Ah, Mhm. Yes, yes, it's true. We for actually, not only Madhvacharya, but all four Acharya we have in yes, our mandir. yes. Vallabhacharya, Madhvacharya, Ramanujacharya, and Vishnudasacharya. Yes. Yes. So I Very- think it will be nice if you write in English some like small article and we will be share because so many Vaishnavas deluded by their preachings and it's very bad. And I think it's like about 300 followers they have approximately in some Telegram chat. They have maybe 200-300 followers, and most of them previously was from Gaudiya Vaishnava Sampradaya. And they, by this preaching, they totally deluded them. And they says that, oh, okay, it's everything useless what Prabhupada says. We will follow Madhvacharya. But they don't know what is really Madhvacharya Siddhanta. That Madhvacharya never criticize any Vaishnava. Mhm. Yeah. Okay, Such. sir. Hare Namaha. Okay, thank you so much. Okay, okay, okay. धन्यवाद. क्षम्यतां कालयापनाय क्षम्यताम्. नैव अयं विचारः इदानीं प्रवृत्तः इति अहं न ज्ञातवान् माम् आम् बहु समीचीनं. यदि भवान् किमपि लेखनं लघु लिखिष्यति कदाचित् बहु समीचीनं. वयं प्रसारयामः रूस् भाषायां प्रसारयामः. भवतां यत् वर्तते किं नाम उपाधिः भवान् महाविद्वान् मध्वानुयायिनः अत एव वयं वदामः पश्यन्तु एतत् साक्षात् मध्वानुयायिनस्य लेखनं पश्यतु महाविद्वान् लिखितवान् एतत् मया श्रुतं तद्दिने मया उक्तम् एतत् श्रुतं मया इदानीम् इस्कान् सम्प्रदाये अपि हरे राम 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 हरे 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 कृष्ण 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 हरे हरे इति मन्त्रजपं कुर्वन्ति इति परन्तु अयं मन्त्रः भवितुम् अर्हति वा न वा इति प्रश्नः तत्र समुत्पन्नः किम् अयं श्लोकः एव मन्त्रो वा इति अयं श्लोकः अस्य श्लोकस्य पठनेन पुनः अस्माकं भगवद्ध्यानं कर्तुं शक्यते स्मर्तव्यः सततं विष्णोः स्मरणं भवति स्मर्तव्यः सततं विष्णुः विस्मर्तव्यो न जातुचित् सर्वे विधिनिषेधाः स्युः एतयोरेव किङ्कराः इति उक्तम् अतः विष्णोः स्मरणं करणीयं चेत् हरे राम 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 हरे हरे इति यदि क्रियते तर्हि भगवतः विष्णोः स्मरणम् अवश्यं जायते एव तत्र चिन्ता नास्ति मन्त्रः अयं मन्त्रो वा न वा इति विचारः श्लोकेनापि भगवत्स्मरणं कर्तुं शक्यते मन्त्रः एव आवश्यकः इति नास्ति नियमः मन्त्रः नाम कश्चन ऋषिः भवेत् किञ्चित् छन्दः इति भवेत् अनन्तरं देवः कश्चन भवेत् इदानीम् अहं किं पत्रिस्वामिनं प्रति अनन्तरं भक्तिविज्ञानस्वामिनं प्रति अहमेव मन्त्रोपदेशं कृतवान् कृष्णमन्त्रोपदेशम् अर्थात् ओम क्लीं कृष्णाय नमः ओम अथवा श्रीः क्लीं कृष्णाय नमः श्रीः अयं मन्त्रः श्रीः क्लीं कृष्णाय नमः श्रीः अयमेव मन्त्रः मन्त्रस्य किञ्चित् बीजाक्षरं भवति क्लीं इति बीजाक्षरं श्रीः क्लीं कृष्णाय नमः
श्रीः इति वक्तव्यम्। अस्य श्री कृष्णमहामन्त्रस्य ब्रह्मा ऋषिः दैवी गायत्री छन्दः श्रीगोपालकृष्णो देवता इति भवेत्। ब्रह्मा ऋषिः दैवी गायत्री छन्दः श्रीगोपालकृष्णो देवता। श्रीगोपालकृष्णप्रसासिद्ध्यर्थे जपे विनियोगः। एवं करं गृहीत्वा अत्र श्रीः क्लीं कृष्णाय नमः, श्रीः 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 इति यदि जपः क्रियते, अयं मन्त्रः, मन्त्रस्य जपं कर्तुं शक्यते। अयं मन्त्रः इदानीं दशवारं, शतवारं, सहस्रवारं मन्त्रस्य जपं कर्तुं शक्यते। इमं मन्त्रं स्वीकृत्य प्रतिदिनं जपं करणीयं भवति। मध्वाचार्यैः एवमुक्तम्। यतः वैष्णवत्वं कदा सिद्ध्यति इत्यस्य पञ्च आवश्यकम् इति उक्तं किल। वैष्णवत्वात् पुण्ड्रः नाम भवेत्, ऊर्ध्वपुण्ड्रः भवेत्, नाम भवेत्। विष्णोः नाम त्रिविक्रमः पद्मावती इति भगवत्सम्बद्धं नाम भवेत्। अनन्तरं तापः इति वर्तते। तापः नाम तत्र तप्त शङ्खचक्रधारणम्। मन्त्रः क्लीं श्रीः क्लीं कृष्णाय नमः, श्रीः। एतत् पञ्च यदि भवति तर्हि सः वैष्णवो भवति इति विष्णुपुराणेऽपि वर्तते। सर्वत्रापि अयं विचारः वर्तते एव। अतः तदर्थं तत्सर्वं स्वीकरणीयं भवति। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। अयं श्लोकः केवलं मन्त्रः इति व्याहर्तुं न शक्यते। यतः हरे राम इति मन्त्रस्य ब्रह्मा ऋषिः इति नोच्यते। ऋषि छन्दः देवता। सर्वस्यापि मन्त्रस्य कश्चन ऋषिः भवति, किञ्चित् छन्दः भवति, कश्चन देवः भवति। धन्वन्तरी मन्त्रः वर्तते। अस्य श्री धन्वन्तरी महामन्त्रस्य ब्रह्मा ऋषिः दैवी गायत्री छन्दः धन्वन्तरी परमात्मा देवता इति वर्तते। तथा गणेशमन्त्रो वा भवेत्, शिवमन्त्रो वा भवेत्, यः कोऽपि मन्त्रः यदि भवति तर्हि तस्य कश्चन ऋषिः, छन्दः, देवः इति तत्र भवति। परन्तु इस्कान् मध्येपि किं क्रियते? हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। अयमेव मन्त्रः। अस्य मन्त्रस्य पुनः कियद्वारं 16 सहस्रवारं वा प्रतिदिनं जपः करणीयम् इति वर्तते। परन्तु किं भवति इति मम विचारः। मम विचारः कः? मध्वाचार्यैः किमुक्तं, वेदव्यासैः किमुक्तं? स्मर्तव्यः सततं विष्णुः, विस्मर्तव्यो न जातुचित्। सर्वे विधिनिषेधाः स्युः, एतयोरेव किङ्कराः। निरन्तरं विष्णुस्मरणं भवेत्। विष्णुस्मरणार्थं यदि अयं श्लोकः पठ्यते तेनापि विष्णोः स्मरणं भवति। हरे राम राम हरे कृष्ण इत्यनेन रामस्य स्मरणं भवति, कृष्णस्य स्मरणं भवति।
लक्ष्यप्राप्तिः इति मुख्यं एवं लक्ष्यं तदपि भवति तदा एवञ्च नैव भगवत् स्मरणं सर्वदा भवेत् भगवत् स्मरणार्थम् एतत् कर्तुं शक्यते जपमेव करणीयम् इति नास्ति नियमः अतः किमुच्यते भागवते किमुच्यते अस्माभिः अन्तिमकाले किं करणीयम् इति चेत् अयमेव इदानीं द्वितीयस्कन्धे तदेव उक्तम् अन्तिमक्षणे अस्माकं भगवत्स्मरणम् आवश्यकम् जीवनस्य परमं लक्ष्यं किम् जीवनस्य परमं लक्ष्यं किम् इति चेत् अस्माकम् अन्तिमक्षणे भगवत्स्मरणं श्रीकृष्णस्य स्मरणं भवेत् अन्तकाले च मामेव स्मरन् अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं सन्तमेवेति कौन्तेय सदा मद्भाव भावितः सन्ततं चिन्तयानन्तम् अन्त्यकाले विशेषतः इति मध्वाचार्यैः एतदेव उक्तम् अन्त्यकाले भगवत् स्मरणं झटिति नैव आगच्छति अतः निरन्तरस्मरणं यदि क्रियते तर्हि अन्त्यकालेपि भगवत् स्मरणम् आगच्छति अतः निरन्तरं भगवतः स्मरणं करणीयम् इति वर्तते भगवत् स्मरणार्थं कः उपायः उपायः कः भगवत् स्मरणार्थम् इति चेत् भागवतस्य कथा यदि श्रूयते तर्हि भगवान् श्रीकृष्णः मनसि तिष्ठति सर्वदा भगवच्चिन्तनं भवति तदेव भगवत्स्मरणम् एवञ्च भगवत्स्मरणार्थं किं करणीयं विशेषरूपेण भगवत्कथा श्रवणी भगवत्कथा श्रोतव्या भगवत्कथायाः निरन्तरं श्रवणं करणीयम् तेन किं भवति यदि रामायणकथा यदि श्रूयते तेन किम् अस्माकं प्रयोजनम् अस्माकं मनसि रामः आगच्छति रामस्य स्मरणं भवति रामस्य स्मरणार्थं सुलभोपायः कः कथायाः श्रवणम् यदि जपः वर्तते यद्यपि ओम मया उक्तं किल श्रीः क्लीं कृष्णाय नमः श्रीः क्लीं कृष्णाय नमः एवं यदि क्रियते निद्रा आगच्छति कथायां पुनः अस्माकं मनसः अभिरुचिः भवति कथायाः श्रवणे अस्माकं श्रवणात् अस्माकं मनसि आनन्दः भवति अतः मन्त्रजपादपि भागवतकथादिकं कथायाः श्रवणं करणीयं भवति तेन किं भवति स्मर्तव्यः सततं विष्णोः स्मरणं भवति तेन किं भवति अन्त्यकाले अस्माकं भगवत् स्मरणं जायते यस्य अन्त्यकाले भगवत् स्मरणम् आगच्छति सः मुक्तो भवति ये शास्त्रस्य अयमेव सारः एवं किल अतः कश्चन यदि तत्र यदि कश्चन व्यत्यासो भवति सः व्यत्यासविषये अस्माकं ध्यानम् अधिकं न भवेत् हरे नमः पुनः एकवारं सर्वं वदामि धन्यवादः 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 हरे नमः